श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे सप्तदशोत्तरशततमः सर्गः। रामसमीपे सीतानयनम्। स उवाच महाप्राज्ञम् अभिगम्य प्लवङ्गमः रामं वचनमर्थज्ञः वरं सर्वधनुष्मताम्। यन्निमित्तोऽयमारम्भः कर्मणां च फलोदयः तां देवीं शोकसन्तप्तां मैथिलीं द्रष्टुमर्हसि। सा हि शोकसमाविष्टा बाष्पपर्याकुलेक्षणा मैथिली विजयं श्रुत्वा तव हर्षम् उपागमत्। पूर्वकात् प्रत्ययाच्चाहम् उक्तो विश्वस्तया तया भर्तारं द्रष्टुमिच्छामि कृतार्थं सह लक्ष्मणम्। एवमुक्तो हनुमता रामो धर्मभृतां वरः अगच्छत् सहसा ध्यानम् ईषद्बाष्पपरिप्लुतः। दीर्घम् उष्णं विनिश्वस्य मेदिनीम् अवलोकयन् उवाच मेघसङ्काशम् विभीषणमुपस्थितम्। दिव्याङ्गरागां वैदेहीम् दिव्याभरणभूषिताम् इह सीतां शिरस्नाताम् उपस्थापयमाचिरम्। एवमुक्तस्तु रामेण त्वरमाणो विभीषणः प्रविश्यान्तःपुरं सीतां स्वाभिः स्त्रीभिरचोदयत्। ततः सीतां महाभागां दृष्ट्वोवाच विभीषणः मूर्ध्नि बद्धाञ्जलिः श्रीमान् विनीतो राक्षसेश्वरः। दिव्याङ्गरागा वैदेही दिव्याभरणभूषिता यानम् आरोह भद्रन्ते भर्ता त्वां द्रष्टुमिच्छति। एवमुक्ता तु वैदेही प्रत्युवाच विभीषणम् अस्नाता द्रष्टुमिच्छामि भर्तारं राक्षसाधिपा। तस्यास्तद्वचनं श्रुत्वा प्रत्युवाच विभीषणः यदाह राजा भर्ता ते तत् तथा कर्तुमर्हसि। तस्य तद्वचनं श्रुत्वा मैथिली भर्तृदेवता भर्तृभक्तिव्रता साध्वी तथेति प्रत्यभाषत। ततः सीतां शिरस्नातां युवतीभिरलङ्कृतां महार्हाभरणोपेतां महार्हाम्बरधारिणीम् आरोप्य शिबिकां दीप्तां परार्थ्याम्बरसंवृतां रक्षोभिर्बहुभिर्गुप्ताम् आजहार विभीषणः। सोऽभिगम्य महात्मानं ज्ञात्वापि ध्यानमास्थितं प्रणतश्च प्रहृष्टश्च प्राप्तां सीतां न्यवेदयत्। तामागताम् उपसृत्य रक्षो गृहचिरोषिताम् हर्षोदैन्यञ्च रोषश्च त्रयं राघवमाविशत्।
ततः पार्श्वगतं दृष्ट्वा सविमर्शं विचारयन् विभीषणमिदं वाक्यम् अहृष्टं राघवोऽब्रवीत्। राक्षसाधिपते सौम्य नित्यम् मद्विजये रता वैदेही सन्निकर्षं मे शीघ्रं समुपगच्छतु। स तद्वचनमाज्ञाय राघवस्य विभीषणः तूर्णम् उत्सारणे यत्नं कारयामास सर्वतः। कञ्चुकोष्णीषिणस्तत्र वेत्रजर्जरपाणयः उत्सारयन्तः पुरुषाः समन्तात् परिचक्रमुः। वृक्षाणां वानराणां च राक्षसानां च सर्वशः बृन्दान्युत्सार्यमाणानि दूरम् उत्ससृजुस्तदा। तेषाम् उत्सार्यमाणानां सर्वेषां ध्वनिरुत्थितः वायुनोद्वर्तमानस्य सागरस्येव निस्वनः। उत्सार्यमाणांस्तान् दृष्ट्वा समन्ताज्जातसम्भ्रमान् दाक्षिण्यात् तदमर्षाच्च वारयामास राघवः। संरब्धश्चाब्रवीद्रामः चक्षुषा प्रदहन्निव विभीषणं महाप्राज्ञं सोपालम्भमिदं वचः। किमर्थं माम् अनादृत्य क्लिश्यतेऽयं त्वया जनः निवर्तयैनम् उद्योगं जनोऽयं स्वजनो मम। न गृहाणि न वस्त्राणि न प्राकारास्तिरस्क्रियाः नेदृशा राजसत्काराः वृत्तमावरणं स्त्रियाः। व्यसनेषु न कृच्छ्रेषु न युद्धेषु स्वयंवरे न क्रतौ न विवाहे च दर्शनं दुष्यति स्त्रियाः। सैषा युद्धगता चैव कृच्छ्रे च महति स्थिता दर्शने स्यान दोषः स्यात् मत्समीपे विशेषतः। विसृज्य शिबिकां तस्मात् पद्भ्यामेवोपसर्पतु समीपे मम वैदेहीं पश्यन्त्वेते वनौकसः। तदानय समीपं मे शीघ्रं येनां विभीषण सीता पश्यतु मामेषा सुहृद्गणवृतं स्थितम्। एवमुक्तस्तु रामेण सविमर्शो विभीषणः रामस्योपानयत् सीतां सन्निकर्षं विनीतवत्। ततो लक्ष्मणसुग्रीवौ हनूमांश्च प्लवङ्गमः निशम्य वाक्यं रामस्य बभूवुः व्यथिता भृशम्। कळत्रनिरपेक्षैश्च इङ्गितैरस्य दारुणैः अप्रीतमिव सीतायां तर्कयन्ति स्म राघवम्। लज्जया त्ववलीयन्ति स्वेषु गात्रेषु मैथिली विभीषणेनानुगता भर्तारं साभ्यवर्तत।
सा वस्त्रसंरुद्धमुखी लज्जया जनसंसदि रुरोदासाद्य भर्तारम् आर्यपुत्रेति भाषिणी। विस्मयाच्च प्रहर्षाच्च स्नेहाच्च पतिदेवता उदैक्षत मुखं भर्तुः सौम्यं सौम्यतरानना। अथ समपनुदन्मनः क्लमं सा सुचिरमदृष्टमुदीक्ष्य वै प्रियस्य वदनमुदितपूर्णचन्द्रकान्तम् विमलशशाङ्कनिभानना तदानीम्। इति आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 17 सर्गः।